Bhagavad Gita, Chapter 3, Text 8. Niyatam, niyatam, kuru, kuru, karma, karma, niyatam kuru, niyatam kuru, niyatam kuru karma, niyatam kuru karma, tvam, tvam, niyatam kuru karma, tvam, niyatam kuru karma, tvam, niyatam kuru karma, tvam, karma, karma, ज्यायो ज्यायो कर्म ज्यायो हि अकर्मणः अकर्मणः हि अकर्मणः ह्यकर्मणः कर्म ज्यायो ह्यकर्मणः कर्म ज्यायो ह्यकर्मणः कर्म ज्यायो ह्यकर्मणः नियतं कुरु कर्म त्वं कर्म ज्यायो ह्यकर्मणः नियतं कुरु कर्म त्वं कर्म ज्यायो ह्यकर्मणः नियतं कुरु कर्म त्वं कर्म ज्यायो ह्यकर्मणः शरीर शरीर यात्रापि यात्रापि शरीरयात्रापि शरीरयात्रापि च ते शरीरयात्रापि च ते शरीरयात्रापि च ते शरीरयात्रापि च ते न प्रसिद्धेद प्रसिद्धेद न प्रसिद्धेद न प्रसिद्धेद अकर्मणः अकर्मणः न प्रसिद्धेद कर्मणः न प्रसिद्धेद कर्मणः न प्रसिद्धेद कर्मणः शरीरयात्रापि च ते न प्रसिद्धेद कर्मणः शरीरयात्रापि च ते न प्रसिद्धेद कर्मणः शरीरयात्रापि च ते न प्रसिद्धेद कर्मणः नियतं कुरु कर्म त्वं कर्म ज्यायो ह्यकर्मणः शरीरयात्रापि च ते न प्रसिद्धेद कर्मणः नियतं कुरु कर्म त्वं कर्म ज्यायो ह्यकर्मणः शरीरयात्रापि च ते न प्रसिद्धेद कर्मणः नियतं कुरु कर्म त्वं कर्म ज्यायो ह्यकर्मणः शरीरयात्रापि च ते न प्रसिद्धेद कर्मणः। हरे कृष्णा।